ॐ श्रौत्रार्हन्ति चणैरुन्नैर्महर्षिभिरहर्दिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 18 पाठाः गतपाठाः प्रवृत्ताः। अस्मिन् 18 पाठे तत्र सर्वादौ सूत्रम् अस्माभिः यत् पठितं, विगतपाठे यद् आरब्धं सूत्रम् अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा इति, तस्य सूत्रस्य विषये विशेषाः केचन पठिताः। आदौ तु तत्र उक्तं प्राचाङ्ग्रहणमत्र पूजार्थं भवति, किञ्च अलम् अपि च खलु एतद् उभयम् उपपदभूतम् अस्ति चेदपि तत्र अमैवाव्ययेन इति नियमात् न उपपदसमासः इति तत्र उच्यते सिद्धान्ततया। ततः दोदद्घोः इति दलादेशे अलन्दत्वा इति रूपं सिद्धं भवति। पीत्वा खलु इत्यत्र तु तत्र पाधातोः घुमास्थाकापजहाति सांहलीति ईत्वं च तत्र स्मारितं। ततश्च अलङ्खल्वोः इति कुतः उच्यते इति दलकृत्यं प्रदर्शयता तत्र प्रत्युदाहृतं माकार्षीत्। अत्र अलम् इति उपपदम् अथवा खलु इति उपपदं वा नास्ति इति कृत्वा कृधातोः तत्र त्वा इति प्रत्ययः न भवत्येव, प्रत्युत तत्र नाम लुङ् एव भवति इति। सर्वलकारापवादः लुङ् तत्र प्रदर्शितः इति। ततः प्रतिषेधयोः किम् अलङ्कारः इत्यत्र भूषणार्थे वर्तते। तत्र अलम् इति उपपदं न तु तत्र प्रतिषेधार्थे वर्तते, अतः कृत्वा तत्रापि क्त्वा प्रत्ययः न भवति। ततः अनन्तरम् अस्माभिः सूत्रं पठितम् उदीचां मानो व्यतिहारे इति। व्यतिहारे अर्थे मानः क्त्वा स्यात् इति अर्थः दृष्टः। ततः अपूर्वकालार्थमिदम् इति च तत्र उक्तं। ततः मयतेर्दन्यतरस्याम् इति विकल्पेन इत्व विधायकं सूत्रं पठितं। मेङः इकारोन्तादेशः स्याद्वाल्यपि तत्र उदाहरणद्वयम् इत्वविकल्पेन दृष्टम्। अपमित्य याचते, अपमाय याचते इति वा उभयथापि प्रयोगः शक्यः इति। ततः उदीचाङ्ग्रहणात् यथा प्राप्तमपि तेन याचित्वा अपमयते इति अपि भवति इत्युक्तम्। ततः परावरयोगे च इति अग्रे सूत्रं पठितं। परेण पूर्वस्य अवरेण परस्य योगे गम्ये धातोः क्त्वा प्रत्ययः स्यात्, क्त्वा स्यात् इति उक्तं। तत्र उदाहृतं क्रमेण अप्राप्य नदीं पर्वतः, परनदीयोगोत्र पर्वतस्य नाम परेण योगे सति इदम् उदाहरणम्। अवरेण योगे सति तत्र अतिक्रम्य पर्वतं स्थिता नदी, अवरपर्वतयोगोत्र नद्याः इति तत्र उदाहरणस्य अर्थः अपि तत्र अस्माभिः ज्ञातः। तदनन्तरम् अग्रिमसूत्रं क्त्वा प्रत्ययविधायकं पठितं। समानकर्तृकयोः पूर्वकाले तस्य अर्थः दृष्टः। समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः क्त्वा स्यात् इति। तत्र उक्तं क्त्वा तु अव्ययकृतः भावे भुक्त्वा व्रजति, नाम भावार्थके अत्र भुक्त्वा व्रजति इत्यादिषु क्त्वा प्रत्ययः भवति इति भावः। ततः उक्तं द्वित्वम् अतन्त्रं, नाम समानकर्तृकयोः इति तत्र क्रियाद्वयमेव किञ्चन अपेक्षितम् अस्ति इति नास्ति।
नाम द्वित्वम् अप्रधानं वर्तते, अतः स्नात्वा भुक्त्वा पीत्वा व्रजति इत्येवं प्रयोगाः तत्र द्रष्टव्याः। अनुदात्त इत्यनुनासिकलोपः। क्व विष्णुं नत्वा स्तौति, नत्वा इति प्रयोगे इति भावः, नम इति एतस्य मकारस्य लोपो भवति इत्यर्थः। पठितः। तदनन्तरं स्वरत्यादेः षिकः किति इति नित्यम् इडभावः पूर्वविप्रतिषेधेन भवति इति तत्र उक्तं। स्मृत्वा सूत्वा धूत्वा इत्यादीनि क्तान्तानि इमानि विशिष्टानि रूपाणि तत्र साधितानि। ततः अग्रे सूत्रं पठितं। त्वि स्कन्दिसिन्धोः इति तत्र उक्तम्। एतयोर्न लोपः न स्यात् क्त्वि परे स्कन्त्वा इति रूपं पठितं। ततः ऊदित्वाद् इडुवा स्यन्त्वा स्यन्दित्वा इति रूपद्वयं तत्र च पठितम्। ततः नक्त्वा सेट् इति अग्रे सूत्रं पठितं। सेट् क्त्वा किन्न स्यात् इति अकित्वातिदेशविधायकमिति सूत्रं पठितं। तस्मात् गुणादयो भवन्ति, गुणः भवति इति तस्य फलं शयित्वा इत्यत्र दृष्टं। सेट् इति यदि नोच्येत तदा क्त्वा इत्यत्र अनिडवस्थायामपि तत्र अनिट्कत्वं नैव अस्य अकित्वं स्यात्। तस्मात् नाम धातोः रुवर्णस्य गुणः स्यात्, कर्त्वा इति अनिष्टं रूपं स्यात्। ततः मृड मृद गुध कुशक्लिशपदवसः क्त्वा इति अग्रिमं सूत्रम् अस्माभिः पठितं। मृडादिभ्यः सेट् यः क्त्वा सः कित् भवति इति तस्य अर्थः दृष्टः। मृडित्वा इति रूपं तत्र अस्माभिः साधितं। ततः क्लिशः क्त्वानिष्ठयोः इति वेट् क्लिशित्वा क्लिष्ट्वा इति क्लिशधातोः विशेषः दृष्टः। मृडित्वा इति रूपं तु एकम् इतः पूर्वं साधितमेव। ततः उदित्वा उषित्वा इति अपि दृष्टं। ततः अत्र मृदधातोः रूपं यथा नोक्तं, गुदधातोः न उक्तं, कुशधातोः न उक्तं, तानि रूपाणि अस्माभिः स्वयमेव उक्तानि ज्ञातानि। ततः पूर्वं सन्दर्भे प्रकरणसन्दर्भे ग्रहीसो विपृच्छत्संश्च इति यत् सूत्रं पठितं, तस्य क्त्वा प्रत्ययान्ततया अत्र उदाहरणानि उक्तानि। तत्र उक्तं रुदविद इति कित्वं, रुदित्वा विदित्वा मुषित्वा गृहीत्वा इत्यादीन्यपि तत्र भवन्ति उदाहरणानि इति उक्तम्। ततः तत्र एतावान् विशेषः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। मृड मृद नक्त्वा सेट् इति निषेधस्यापवादः मृडित्वेति कित्वान्न लघुपदगुणः मृदित्वेत्याद्यप्युदाहार्यं क्लिश इति क्लिशहिंसायां दिवादौ। ततः क्त्वा प्रत्ययस्य क्लिशः क्त्वा निष्ठयोः इति वेडित्यर्थः। क्लिशु विबाधने इत्यस्य तु ऊदित्वाद्वेट् उदित्वेति वदधातोः क्त्वा प्रत्ययः वचिस्वपि इति सम्प्रसारणम् उषित्वेति वसधातोः क्त्वा वसदिक्षुतोः रिट् इति इट् सम्प्रसारणं शासिवसि इति शः रुदविद इति कित्वमिति नक्त्वा सेट् इति निषेधस्यापवाद इति भावः नोपधात्थफान्ताद्वा थफौ अन्तौ यस्येति अनैव इतः तु पठनीयमस्ति। सत्यं नोपधादित्यतः तु पठनीयमस्ति। एतावत्पर्यन्तः भागः अस्माभिः गते पाठे अत्र पठितः। अयम् अस्माकं क्रमे अस्य प्रकरणस्य तत्र 18 पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे उत्तरकृदन्तप्रकरणस्यास्य 19 पाठः तत्र अग्रे आरब्धः भवति। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते। नोपधात्थफान्ताद्वा इति तत्र सूत्रस्य पदच्छेदः सर्वादौ द्रष्टव्यः। तत्र नोपधात् इति प्रथमं पदं पञ्चम्यन्तं भवति। थफान्तात् इति अपरं पञ्चम्यन्तं भवति। वा इति अव्ययपदं भवति।
व्याख्याता विग्रहं प्रदर्शयति। थपौ अन्तौ ययौ यस्य इति विग्रहः, नाम थकारः, थश्च फश्च थपौ, तौ थपौ अन्ते यस्य सः थपान्तः तस्मात्। नोपधात् इत्यत्र तु विग्रहः स्पष्टः, नाम सरल एव। नकारः उपधा यस्य सः नोपधः तस्मात् नोपधात् इति। सम्यक्। ततः सेट् क्त्वा कित् स्याद्वा इति सूत्रार्थः उच्यते। मूले सूत्रार्थं पश्यामश्चेत् शेषपूरणेन सूत्रार्थः अयम् उच्यमानः वर्तते। वस्तुतः अत्र सूत्रार्थः नाम यः धातुः नोपधः भवति, नकारः यस्य उपधायां भवति, अपि च थकारान्तः सः धातुः भवेत् अथवा फकारान्तः सः धातुः भवेत्, नोपधत्वं तु अपेक्षितं। ततः परतः इड्युक्तः अथवा इटासहितः यः क्त्वा प्रत्ययः तस्य विकल्पेन किद्वद्भावः भवति इति अस्य सूत्रस्य अर्थः अत्र ज्ञातव्यः। सम्यक्। ततः व्याख्याता किं कथयति पश्यामः। नक्त्वा सेट् इति नित्यनिषेधे प्राप्ते विकल्पोऽयम्। कित्वे सति न लोपः, तदभावे तु नेति मत्वा आह शथित्वेत्यादि। यतः विकल्पेन इदं कित्वं वर्तते, अतः तत्र उदाहरणं पश्यामः खलु मूले शथित्वा शन्थित्वा इति। अतः तत्र कित्वपक्षे, नाम अत्र धातुः शन्थ इति भवति। शन्थ विमोचनप्रतिहर्षयोः इति यः धातुः भवति, तस्मात् धातोः प्रकृते क्त्वा प्रत्ययः भवति, सः क्त्वा प्रत्ययः कित् भवति। अतः कित्वपक्षे प्रकृते अनिदितां हलोपधायाः कित् इत्यनेन न लोपः भवति, यतः अयं धातुः अनिदित् वर्तते इति कृत्वा शथित्वा इति भवति। यस्मिन् पक्षे अस्य कित्वं न भवति तस्मिन् पक्षे तु न लोपः अपि न भवति। अतः शन्थित्वा इति तत्र नकारस्य श्रवणं भवत्येव इति भावः। एवमेव अग्रे तत्र नोपधः अन्यः धातुः गुम्फ इति अस्ति। गुम्फग्रन्थे वस्तुतः तत्र नकारस्य अनुस्वारात् परं परसवर्णं च विधाय गुम्फ इति रूपं लभ्यते। वस्तुतः सः नोपधः गुणफ् इत्येव वर्तते धातुः। अतः कित्वपक्षे न लोपः अनिदितां हलोपधायाः किति इत्यनेन गुम्फित्वा नैव गुफित्वा इति स्यात् खलु। तद् गुफित्वा इति रूपं मूले न दृश्यते, मूले गुम्फित्वा इत्येव दृश्यते। अतः न लोपपक्षीयं रूपम् अस्माभिः स्वयमेव अत्र द्रष्टव्यं। क्वचित् पाठभेदः अपि अस्ति, क्वचित् गुफित्वा इत्यपि मूले दृश्यते। व्याख्याता किं कथयति, शथित्वेत्यादि कोथित्वा रेफित्वा। अस्तु पश्यामः। दलकृत्यं तत् मूले उच्यते। नोपधात् किं कोथित्वा रेफित्वा। तत्र व्याख्याता कथयति कुथ पूतिभावे रिफ कत्थनयुद्धहिंसादानेषु कथयति इह रलो व्युपधात् धलादेः संश्च इति विकल्पोऽपि न भवति नोपधग्रहणसामर्थ्यात् इति। नोपधग्रहणमत्र कृतं वर्तते इति कृत्वा। अतः नोपधत्वम् अनयोः धात्वोः नास्ति इति कृत्वा प्रकृते नाम त्वा यः वर्तते तस्य विकल्पेन कित्वप्रसङ्गः एव न भवति। तर्हि तत्र नक्त्वा सेट्
इत्यनेन अकिद्वद्भावे एव अत्र भवति। अकिद्वद्भावे सति तु लघुपदगुणः प्रकृते भवत्येव इति कृत्वा कोथित्वा रेफित्वा इति रूपद्वयं तत्र सिद्धं भवति। सम्यक् इति एतावान् विशेषः एतत् सूत्रविषये भवति। अधुना वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं वर्तते वञ्चिलुञ्चृतश्च इति दृश्यते मूले व्याख्यायां च सूत्रम्। तत्र वञ्चिलुञ्चृतः इति एकमेव पदं सूत्रे भवति। इदं पदं पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र वञ्चिश्च लुञ्चिश्च ऋतुश्च वञ्चिलुञ्चृतः वञ्चिलुञ्चृतु समाहारद्वन्द्वश्चेत् तस्य पञ्चमी एकवचने वञ्चिलुञ्चृतः इत्येवं भवन्ति रूपाणि। प्रकृते नक्त्वा सेट् इत्यतः क्त्वा इति सेट् इति च अनुवर्तते। असंयोगा लिट् कित् इत्यतः कित् इति अनुवर्तते। नोपधः थपान्ताद्वा इत्यतः वा इति च अनुवर्तते। व्याख्याता कथयति नक्त्वा सेट् इत्यस्यापवादः कित्वविकल्पत्वान्नलोपविकल्पः। सम्यक्। अतः मूले उदाहरणं पश्यामः। मूले सूत्रार्थोऽपि उक्तः सेट् क्त्वा किद्वा अस्तु, नाम एभ्यः वञ्चादिभ्यः धातुभ्यः इति भावः। सम्यक् अस्तु। तर्हि तत्र कथयति अग्रे, नाम उदाहरणानि आदौ पश्यामः। वचित्वा वञ्चित्वा, वञ्चु प्रलम्भने इति धातुः अस्ति खलु, सः नोपदः वर्तते। परसवर्णत्वेन ञकारः दृश्यते, परन्तु नोपदः वनच इत्येव वर्तते। उदित् तत्र सेटः नाम सेटः त्वः विकल्पेन कित्वमिति कृत्वा कित्वपक्षे नलोपः अनितां हलुपदहायाः ङिदित्यनेन नलोपाभावपक्षे तत्र वञ्चित्वा इत्येव रूपं भवति। एवमेव मूले लुचित्वा लुञ्चित्वा इति अस्ति। तत्र लुञ्चु अपनयने नोपदः अयमपि धातुः, अतः तत्र सेटः त्वः कित्वपक्षे नलोपः लुचित्वा इति भवति। सेटः क्त्वः अकित्वपक्षे प्रकृतसूत्रेणैव अकित्वपक्षे लुञ्चित्वा इत्यपि भवति इति भावः। सम्यक्। व्याख्याता कथयति ऋतेरुदाहरति ऋतित्वा अर्तित्वा इति। तर्हि तत्र ऋत् इत्यनेन ऋगतौ इत्येतस्य धातोः निर्देशः खलु कृतः वर्तते। अतः तत्र नैव तथा न, ऋत् इत्येव वर्तते। नाम ऋत् इति तकारान्तः एव अत्र अयं धातुः वर्तते, सौत्रः। तर्हि ऋत् इत्येतस्मात् क्त्वा यः वर्तते तस्य सेटः क्त्वः अकित्व नाम कित्वपक्षे तत्र गुणः न भवति। पुगन्तलघुपदस्य चैतन्येन लघुपदगुणः न भवति। तदेव व्याख्याता कथयति कित्वविकल्पः लघुपदगुणनिषेधविकल्पः। तर्हि यस्मिन् पक्षे कित्वाभावः भवति तस्मिन् पक्षे तु लघुपदगुणः भवत्येव इति कृत्वा, नाम नीति च इत्येतस्य उपस्थितिः तस्मिन् पक्षे न भवति इति कृत्वा ऋ इत्येतस्य अ इति रपरः सन् गुणः प्रवर्तते। अर्तित्वा इति रूपं तत्र सिद्धं भवति। व्याख्याता कथयति ऋतिः सौत्रो धातुः घृणायां तस्य आर्धधातुकविषये ऋतेरीयङ् इत्यस्य विकल्पनात् तदभावे कित्वमिति विकल्प्यते इति तत्र उच्यते। अस्तु। एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति त्रिषिमृषि। मूले यदि पश्यामः तर्हि सूत्रं भवति त्रिषिमृषि कृषेः काश्यपस्य इति अस्ति। तत्र त्रिषिमृषि कृषेः इति
पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। काश्यपस्य इति सप्तमी विभक्तेः षष्ठी विभक्तेः एकवचनान्तं भवति। नक्त्वा सेट् इत्यतः क्त्वा सेट् इत्यनयोः अनुवर्तनं भवति। नोपधार्थभान्ताद् वा इत्यतः वा इत्यनुवर्तते। असंयोगात् लिट् इत्यतः कित् इति च अनुवर्तते। सम्यक्। तर्हि तत्र सूत्रस्य उदाहरणं द्रष्टव्यं। व्याख्याता तु कथयति नक्त्वा सेट् इत्यस्यापवादः। मूले पश्यामश्चेत् एभ्यः नाम केभ्यः? त्रिष्यादयः ये अत्र पठिताः वर्तन्ते तेभ्यः सेट् क्त्वा किद्वा स्यात्। सेट् क्त्वा यः वर्तते सः विकल्पेन कित् भवति इत्युच्यते। किद्वा इत्येव उक्तम्। अस्तु, तर्हि उदाहरणानि द्रष्टव्यानि। तत्र मूले उच्यते त्रिषधातोः उदाहरणमुच्यते खलु। निद्रिषा पिपासायाम् इति धातुः पठितः खलु पूर्वम्। अतः त्रिषित्वा तर्षित्वा किमपि नास्ति। यस्मिन् पक्षे क्त्वः कित्वं तस्मिन् पक्षे गुणाभावः, लघुपदगुणाभावः। यस्मिन् पक्षे कित्वाभावः तस्मिन् पक्षे गुणः भवत्येव। अतः तर्षित्वा इति भवति। एवमेव निद्रिषा पिपासायां मृष तितिक्षायाम् इति धातुः। तस्य कित्वपक्षे क्त्वः कित्वपक्षे मर्षित्वा, क्त्वः कित्वा भावपक्षे मर्षित्वा इति लघुपदगुणः भवति। ततः त्रिषि मृषि कृषेः इत्यस्ति खलु अग्रे कृषधातुः। तत्र कृषेः इत्यत्र कृषविलेखनार्थकः धातुः खलु। अतः तस्य क्त्वः इटः पक्षे कृषित्वा, क्त्वः कित्वपक्षे कृषित्वा लघुपदगुणाभावः, कित्वपक्षे तु कित्वा भावपक्षे तु लघुपदगुणः भवत्येव। कर्षित्वा इति रूपं सिद्धं भवति। समीचीनं। ततः पूर्वं पठितं सूत्रम् अत्र स्मारयन् अस्ति। नाम सन्प्रकरणे पठितं यत् सूत्रं तस्य अत्र स्मारणं कार्यते। रलो व्युपधात्, तत्र सूत्रमासीत् खलु रलो व्युपधात् थलादेः संश्च इति। कथयति व्याख्याता सूत्रार्थमपि स्मारयन् अस्ति। इकारोपधात् उकारोपधात् इकारोपधात् च हलन्तात् रलन्तात् हलादेः परः सन् क्त्वा च सेटौ वा कितौ इति व्याख्यातं प्राक् इति सूत्रं पूर्वं सन् प्रकरणे अस्माभिः व्याख्यातं वर्तते। परन्तु तत्र सनिपरत एव रूपाणि दृष्टानि। अत्र तु त्वः प्रत्ययः वर्तते, क्त्वा इति प्रत्ययः वर्तते। तत्सम्बद्धानि अत्र उदाहरणानि अस्माभिः द्रष्टव्यानि वर्तन्ते। सम्यक्। तत्र रल् प्रत्याहारः इति तत्सर्वं तत्रैव स्पष्टता अस्माभिः प्राप्ता आसीत्। इति वा कित्वं विकल्पेन कित्वम् इति उच्यमानं वर्तते। रलन्तात् हलादेः परः सन् क्त्वा च सेटौ, नाम सेट्कत्वम् अपेक्षितम् अत्रापि क्त्वः प्रत्ययस्य। अस्तु, तर्हि द्युत् इति धातुः दीप्त्यर्थकः। सम्यक्। अयं धातुः उकारोपधः अस्ति, रलन्तः अस्ति, हलादिरपि अस्ति। ततः परतः क्त्वा प्रत्ययः यः विधीयते तस्य इडागमोऽपि भवति। अतः अस्य सेटः क्त्वः विकल्पेन कित्वं भवति। कित्वपक्षे तत्र लघुपदगुणः न भवति इति कृत्वा द्युतित्वा इति उदाहरणं भवति। कित्वा भावपक्षे तु लघुपदगुणः भवति इति कृत्वा द्योतित्वा इति रूपं तत्र सिद्ध्यति। सम्यक्। ततः अग्रे लिखित्वा लेखित्वा, लिखधातुः अपि तादृशः वर्तते। सर्वाः योग्यताः अस्मै सूत्राय याः अपेक्षिताः ताः सर्वाः वर्तन्ते। रलन्तः वर्तते, हलादिर्वर्तते, इदुपधः वर्तते। अतः त्वः
इटः क्त्वः कित्वपक्षे लघुपदगुणः न भवति लिखित्वा इति, क्त्वः कित्वाभावपक्षे लेखित्वा इत्यपि रूपं भवति। तत्र दलकृत्यम् अग्रे प्रस्तौति पृच्छति मूले रलः किं सेवित्वा इति। तर्हि प्रकृते सेवित्वा नाम सिव् इति धातुः भवति। अयं धातुः तु रलन्तः नास्ति, यतः अत्र यः अन्ते वकारः वर्तते सः वकारः रल् प्रत्याहारात् बहिर्भूतः इति कृत्वा प्रकृते कित्वं न भवति इति कृत्वा लघुपदगुणः भवत्येव, सेवित्वा इति भवति। सम्यक्। ततः अग्रे पृच्छति मूले व्युपधात् किं नाम उकारोपधः वा इकारोपधः वा भवतु धातुः इति नोच्यते यदि, तर्हि किं भवेत् इति चेत् वर्तित्वा इत्यादिषु अपि दोषः स्यात्। व्याख्याता कथयति वर्तित्वेति वृतु वर्तने इत्यस्य रूपं नाम ऋतुवर्तने इत्यस्य धातोः इदं रूपं भवति वर्तित्वा। सम्यक्। तर्हि तत्र वृत् क्त्वा प्रत्ययस्य इडागमः भवति, कित्वं न भवति इति कृत्वा लघुपदगुणः भवत्येव इति कृत्वा तत्र वर्तित्वा इति रूपं सिद्धं भवति। नक्त्वा सेट् इत्यनेन कित्वस्य अत्र निषेधः भवति इति बुद्धौ स्थापनीयं। सम्यक्। हलादेः किम् एषित्वा व्याख्याता कथयति एषित्वेति इषधातोः रूपम् इह हलादित्वा भावान् न कित्वविकल्पः, किन्तु नक्त्वा सेट् इति नित्यमेव कित्वा भावान् न गुणनिषेधः। अतः तत्र एषित्वा इति लघुपदगुणः इषधातोः पुगन्तलघुपदस्य चित्तेन लघुपदगुणः भवत्येव इति भावः। सम्यक्। ततः तत्र मूले पृच्छति सेट् किं भुक्त्वा इति। भुजधातुः यः वर्तते सः धातुः सेट् कः नास्ति। अत्र व्युपधत्वं वर्तते, रलन्तत्वं वर्तते, सर्वं वर्तते, परन्तु ततः परतः यः क्त्वा प्रत्ययः वर्तते सः सेट् नाम तस्य इडागमः नास्ति। इडागमः नास्ति इति कृत्वा प्रकृते तत्र एतेन सूत्रेण नाम रलो व्युदहद्धलादेः संश्च इत्यनेन सूत्रेण तत्र कित्वप्रसङ्गः न भवति। नक्त्वा सेट् इत्यपि प्रकृते न प्रवर्तते, यतः नक्त्वा सेट् इत्यत्रापि सेट्कत्वमेव अपेक्षितं भवति। अतः प्रकृते इटः प्रसङ्गः एव न भवति। भुजत्वा इत्यवस्थायां तत्र जकारस्य चोः इत्यनेन कुत्वे सति भुक्त्वा इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः व्याख्याता कथयति पश्यन्तु वसधातोः क्षुधधातोश्च अनुदात्तोपदेशत्वात् इण्निषेधे प्राप्ते तदपवादं स्मारयति। किं भुक्त्वा इति इण्निषेधे प्राप्ते तस्य अपवादः क्षन्तव्यः, भुक्त्वा इति न तदपवादं स्मारयति। किं वसति क्षुधोः रिट् इति मूले पश्यन्तु वसति क्षुधोः रिट् उषित्वा नाम किमुक्तम् अनुदात्तोपदेशत्वात् इणनिषेधे प्राप्ते नाम इणनिषेधः अत्र प्राप्तः भवति। इणनिषेधः नाम एकाच उपदेशेऽनुदात्तात् इति खलु। अतः तत्र इण्निषेधः प्राप्तः वर्तते, परन्तु वसति क्षुधोः रिट् इत्यनेन इडागमः भवत्येव। उषित्वा इति अस्ति। कथयति मृड् मृद् इति कित्वात् वचिस्वपीयजादिनां किति इति सम्प्रसारणं शासि वसि कसीनां च इति शः उषित्वा इति रूपं सिद्धं भवति। एवं खलु। ततः क्षुधित्वा इत्यपि वसति क्षुधोः रिट् इति सूत्रसम्बद्धम् उदाहरणं प्रदत्तं। क्षुधित्वा इति भवति। वसति क्षुधोः क्षोधित्वा इति रूपद्वयं वा तदेव। क्षुधधातोः प्रसङ्गे तु रलो व्युधाद्धलादेः संश्च इत्यनेन सूत्रेण तत्र अस्य सेटः
धकारस्य सेटः क्त्वः विकल्पेन कित्वे सति रूपद्वयं भवति। कित्वपक्षे लघुपदगुणः न भवति, कित्वाभावपक्षे तु तत्र लघुपदगुणः भवत्येव। क्षुधित्वा क्षोधित्वा इति रूपद्वयं भवत्येव। अपि च वस् इत्यत्र तु नक्त्वा सेट् इति नित्यतैव तत्र अकिद्वद्भावः अवगन्तव्यः। नैव अकिद्वद्भावः प्राप्तः भवति, ततः मृड् मृदुगुदुगुषुकृषुविदुपसक्त्वा इत्यनेन किद्वद्भावः पुनः क्रियते एव। क्व उषित्वा किद्वद्भावस्य फलं तत्र भवति वचसुबीजादिनाङ्किति सम्प्रसारणं। तत्सर्वं व्याख्यात्र उक्तमेव। अस्तु, स्पष्टतार्थं मया इतोपि स्मृतं सकृत्। सम्यक् व्याख्याता कथयति, अञ्चुधातोः क्त्वा प्रत्ययस्य उदितो वा इति इड्विकल्पे प्राप्ते आहा। अञ्चुधातोः विहितः यः क्त्वा प्रत्ययः तस्य उदितो वा इत्यनेन इड्विकल्पः प्राप्तः। अतः कथयति अञ्चेः पूजायाम्, एवं खलु। एतत् सूत्रं पूर्वं पठितम् अस्ति। अतः कथयति नाम प्रकृतसूत्रेण नित्यतया इट् भवति। अतः अञ्चित्वा इत्येव इति। गतौ त्विति मूले पश्यन्तु, नाम पूजार्थेव नित्यतया इट्। गतौ तु अक्त्वेत्यपि कथयति, तत्र उदितो वा इति वेट् कत्वा तर्हि तत्र रूपद्वयम् अक्त्वा इत्यपि भवति। इटः अभावपक्षे न लोपः भवति, कुत्वञ्च भवति तत्र, एवं खलु। अनिदितां हलोपतः यः इत्यनेन न लोपः भवति। अच्त्वा चोः इत्यनेन कुत्वे सति अक्त्वा इति अपि न तर्हि तत्र विकल्पः भवति किल, नक्त्वा सेट् इत्येव वा। नक्त्वा सेट् इति तु न भवति। नैव, अत्र वस्तुतः नक्त्वा सेट् इत्यनेनैव व्यवस्था अवगन्तव्या। यतः सेट् क्त्वा किन्न भवति खलु। सेट् नाम यस्मिन् पक्षे इडागमः वर्तते तत्र कित्वं न भवति। कित्वं न भवति चेत् तत्र न लोपः अपि न भवति। यतः अञ्चित्वा इत्येव, नाम पूजार्थभिन्नार्थे गत्यर्थे अपि इति भावः। पूजाभिन्नार्थे गत्यर्थे अपि, पूजाभिन्ने गत्यर्थे अपि इति भावः। यत्र तु इडागमः एव नास्ति उदित्वा, तत्र तु कित्वं भवत्येव। कित्वं भवति इति कृत्वा तत्र न लोपः भवति, अक्त्वा इति रूपं भवति। अतः अपि न गत्यर्थे अपि अञ्चित्वा इति रूपम् अवगन्तव्यं। सम्यक्। ततः लुभित्वा लोभित्वा व्याख्याता कथयति, व्याली कृत्य इत्यर्थः। लुभविमोहने तुदादिः। विमोहनं व्याकुलीकरणमिति इति वृत्तिः। वस्तु व्यालीकृत्य व्याकुलीकृत्य इति लेखनीयं। तत्र पाठः ईषत् भ्रष्टः वर्तते, एवं खलु। अतः तदेव कथयति, रलो विवधाद्धलादेः इति कित्वविकल्पः भवति। तर्हि कित्वपक्षे तत्र गुणः न प्रवर्तते लुभित्वा, कित्वा भावपक्षे लघुपदगुणः प्रवर्तते एव लोभित्वा इति भवति। कथयति, तत्र तीषसः लुभरुष इति अस्ति खलु सूत्रं। कथं सूत्रमस्ति, तीषसः लुभरुषरिषः इति सूत्रं पूर्वं पठितं खलु। तत्र इच्छत्यादेः परस्य तादेः आर्थधातुकस्य इड्वा स्यात्, एवं खलु। रोषिता रोष्टा ति ईश इति खलु भवति तत्र विग्रहः। ति इष इति दीर्घः भवति। अतः तकारादिः आर्धधातुसंज्ञकप्रत्ययः परतः अस्ति इति, तर्हि तस्य विकल्पेन इडागमः भवति इति तेन उच्यते। केन, तीषेत्यादिसूत्रेण। तत्र व्याख्याता कथयति, तत्र तीषसः इति इड्विकल्पे आहा लुभो विमोहने इति मूले पश्यन्तु। लुभो विमोहने इत्यपि पूर्वं पठितम्। इति इट् अविमोहने तु लुब्ध्वा इत्यस्ति, नाम इड्विकल्पव्यवस्था उक्ता। अतः एव रूपद्वयं लुभित्वा लोभित्वा इति लब्धं खलु इति भावः। कथयति, नित्यमिति शेषः। विमोहनार्थे तु नित्यम् इट्
ईडागमः इति भावः। विमोहनार्थः लुभः त्वानिष्ठयोः इट् स्यात् न तु गार्ध्ये इति व्याख्यातं प्राक्। अविमोहनेत्विति गार्धे तु तीषसः इति इड्विकल्पे लुभित्वेत्यपि भवति। तत्रापि उभयतः रूपं लुभित्वा लुब्ध्वा इति। अभिकाङ्क्ष्य इत्यर्थः। विमोहने तु लुब्ध्वा इति अपपाठः। विमोहने यदि लुब्ध्वा इति प्रयोगः श्रूयमाणः अस्ति तर्हि तु अपपाठः, तत्र लोभित्वा इत्येव स्यात् इति अभिप्रायः। सम्यक् इति अयम् अत्र विशेषः भवति। पूर्वं पठितानि सूत्राणि अपि स्मारितानि। ऋषिमृषिकृषयः काश्यपस्यति इत्यत्र। ततः अग्रिमं सूत्रं पठामः अधुना। मूले व्याख्यायाञ्च सूत्रं दृश्यते। ध्रुवृश्च्योः क्त्वी ईडागमविधायकमिदं सूत्रं भवति ईट् प्रकरणस्थं। तत्र ध्रुवृश्च्योः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। पञ्चम्यर्थे अत्र षष्ठी भवति। क्त्वी इति क्त्वा इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति। जृश्च व्रश्चिश्च ध्रुवृश्ची तयोः ध्रुवृश्च्योः इति विग्रहः द्रष्टव्यः। पञ्चम्यर्थे षष्ठी इत्युक्तमेव। प्रकृते वसतिक्षुधो रिट् इत्यतः इड् इत्यनुवर्तते। व्याख्याता तत्र साक्षात् उदाहरणचर्चामेव कुर्वन्नस्ति। मूले सूत्रार्थं पश्यामः। आभ्यां परस्य क्त्वः इट् स्यात्। जृ इति यः धातुः, जृष वयोहानो इति षित् यः धातुः, तस्मात् परतः अपि च व्रश्च टु ओ व्रश्चुच्छेदने नैव ओ व्रश्चुच्छेदने इति धातुः खलु। तस्माच्च परतः क्त्वः नाम क्त्वा प्रत्ययः यः भवति तस्य ईडागमः भवति इति भावः। जरित्वा जरित्वेति कथयति। शुकः किति निषेधे प्राप्ते विधिः अयम् आरब्धः इति भावः। ब्रूतो वा इति इटो दीर्घविकल्पः। अतः जरीत्वा जरित्वा इति रूपद्वयं भवति। त्वा प्रत्ययस्तु तदेव समानकर्तृकयोः पूर्वकाले त्वा प्रत्ययविधाने वयम् इड् व्यवस्थां चिन्तयन्तः स्मः इत्यपि बुद्धौ भवतु। ततः व्रश्चित्वा इति पठ्यते। व्याख्याता कथयति अत्र ऊदित्वात् इड् विकल्पे प्राप्ते नित्यमिट् केन इति स्वरति सूति सूयति धूयोदितो वा इत्यनेन सूत्रेण नित्यम् इट् इत्युक्तं। ततः नत्वा सेट् इति कित्वनिषेधान्न सम्प्रसारणं, तेन कित्वनिषेधः क्रियते इति कृत्वा सम्प्रसारणं न भवति। अतः वृश्चित्वा इत्येव भवति इति भावः। सम्यक्। अग्रिमं सूत्रम् अधुना पश्यामः। तत्र त्वाप्रत्ययसम्बद्धं सूत्रं इड् विकल्पविधायकं। तत्र सूत्रं भवति उदितो वा इति। उदितः इति तत्र पञ्चम्यन्तं भवति, वा इति प्रथमान्तं भवति। द्वे पदे अस्मिन् सूत्रे भवतः तत्र उत् इत् यस्य सः उदित् भवति, तस्मात् उदितः एवं विग्रहः ज्ञेयः। वा इति तु अव्ययमेव अस्ति। ततः दृवृश्च्योः क्त्वि इति इत्यतः क्त्वि इति अनुवर्तते, परन्तु विभक्तिविपरिणामं सम्प्राप्य तत्र क्त्वः तत्र क्त्वि इति सप्तम्यन्ततया वर्तते, प्रकृते क्त्वः इति षष्ठ्यन्ततया अवगन्तव्यः। अतः साक्षात् ततः अग्रिममेव इदं सूत्रं भवति। सम्यक्। वसतिकृतोरिट् इत्यतः इट् इति च अनुवर्तते। व्याख्याता कथयति क्त्व इति जृवृश्च्योः इति पूर्वसूत्रात् तदनुवर्तेति भावः। सूत्रार्थं पश्यामः। उदितः परस्य नाम उदिति यः धातुः वर्तते यः कोऽपि, तस्मात् परस्य क्त्वः इड् वा स्यात्। डकारः हल्त्वेन पठनीयः। अस्तु।
इड् वा स्यात् नाम विकल्पेन इड् भवति। व्याख्याता कथयति अप्राप्तविभाषेयं सम्यक् उदितः इड् विकल्पः न प्राप्तः इति कृत्वा अप्राप्तविभाषा एषा भवति। शमित्वा इति उदाह्रियते। तत्र शम उपशमे इति भवति धातुः। तस्मात् धातोः क्त्वा प्रत्ययः। अतः इट् पक्षे शमित्वा शम् ईत्वा शमित्वा इति भवति। इडभावे त्वाः अनुनासिकस्य इति मूले अनुनासिकस्य कुज्झलोः इति तदेव किल तदेव तत् अनुनासिकस्य कुज्झलोः इति अनुनासिकस्य लोपः भवति। अतः शमित्वा इति इत्यस्ति। ततः अन्यत् धातुं स्वीकरोति। शमु इति धातुः भवति खलु, तस्य नैव शमित्वा इति साधितं खलु एतावता। इटः पक्षे साधितं तर्हि क्षन्तव्यः। अनुनासिकस्य गुज्झलोः इत्यनेन दीर्घः भवति सत्यम्। इटः अभावपक्षे अनुनासिकस्य धातोः दीर्घः भवति। तर्हि तत्र शकारोत्तरवर्ती यः अकारः वर्तते तस्य दीर्घः भवति। अतः शां त्वा मकारस्य अनुस्वारः तस्य परसवर्णत्वं शान्त्वा इति भवति। अतः शमित्वा शान्त्वा इति रूपद्वयं भवति। सम्यक्। ततः दिवु क्रीडाविजिगीषादिषु अर्थेषु उदितधातुः पठितः खलु, तस्य सोऽपि उदितः अस्ति। अतः क्त्वः विकल्पेन इडागमः भवति। तदेव कथयति द्यूत्वा देवित्वा। व्याख्याता कथयति द्यूत्वा देवित्वेति दिवधातुः उदित्वात् त्वायाम् इड्विकल्पः। सम्यक्। त्वा परतः इड्विकल्पः भवति। अतः न क्त्वा सेट् यदा क्त्वा अस्ति तदा तु सः कित् न भवति। तथा चेत् गुणः भवति देवित्वा। इडभावे तस्य अकित्वमपि न भवति। अतः लघुपदगुणः अपि तत्र निषिद्धः भवति द्यूत्वा। व्याख्याता कथयति इडभावपक्षे छोः षूडनुनासिकदिवस्य ऊठि इकारस्य यणि द्यूत्वेति रूपम्। इट्पक्षे तु नक्त्वा सेट् इति कित्वनिषेधात् उपधागुणः इति भावः। सम्यक् इत्यस्ति। क्त्वा सेट् इति कित्वनिषेधात् उपधागुणः भवत्येव। अस्तु इति अस्मिन् सूत्रे विशेषः भवति। उदितो वा इत्यत्र। अतः उदितं धातुं दृष्ट्वा ततः त्वा प्रत्ययः यदि परतः भवति तर्हि विकल्पेन इड् व्यवस्था तत्र अवगन्तव्या। सम्यक्। अग्रे सूत्रं भवति क्रमश्चक्त्वी इति। तत्र क्रमः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। क्ति इति सप्तम्यन्तं भवति। षाष्ठम् इदं सूत्रं भवति। दीर्घविकल्पप्रतिपादकम् इदं सूत्रं भवति। व्याख्याता कथयति नोपधायाः इत्यतः उपधायाः इति तनोतेर्विभाषा इत्यतः विभाषा इति ढ्लोपे पूर्वस्य दीर्घोणः इत्यतः दीर्घः इति अनुनासिकस्य उज्ज्वलोः इत्यतः झल्ग्रहणं च अनुवर्तते। क्वचिदेकदेशोऽप्यनुवर्तते इति न्यायात्। अस्तु। तदा क्रम उपधाया इति मूले सूत्रार्थः दृष्टः। क्रमः उपधायाः नाम क्रमोपादविक्षेपे इति यः धातुः वर्तते तस्य तत्र उक्तम् उपधायाः वा दीर्घः स्यात् झलादौ क्त्वि परतः नाम तादृशक्त्विप्रत्ययपरतः यः झलादिः भवति। झलादित्वं तु इडभावपक्षे एव भवति। इट् पक्षे तु झलादित्वं न लभ्यते। उदित अयं धातुः इति कृत्वा उदितो वा इति पठितेन सूत्रेणैव तत्र इडविकल्पः अपि द्रष्टव्यः। सम्यक्। व्याख्याता कथयति अनुनासिकस्य गुज्झलोः इति नित्ये प्राप्ते विकल्पोऽयं नाम दीर्घस्य नित्ये प्राप्ते अयं विकल्पः भवति इति भावः। तर्हि क्रान्त्वा उदितो वा इत्यनेन इडभावपक्षे इदं तदेव कथयति क्रमुधातोरुदित्वात्
इड् विकल्पः सम्यक्। अतः तत्र दीर्घः च भवति। नैव इड् विकल्पः भवति। तत्र इडभावपक्षे प्रकृतक्रमश्चक्त्वि इत्यनेन दीर्घः भवति क्रान्त्वा, मकारस्य अनुस्वारः परसवर्णत्वेन क्रान्त्वा इति भवति। यत्र तु तर्हि दीर्घविकल्पः खलु, तर्हि क्रान्त्वा इति दीर्घपक्षे, क्रन्त्वा इति दीर्घाभावपक्षे। सम्यक्। ततः कथयति झलिकिं क्रमित्वा, नाम यत्र उदितो वा इत्यनेन इडागमः भवति तदा तु क्त्वः झलादित्वं नास्ति खलु, झलादित्वं नास्ति इति कृत्वा तत्र इड्विकल्पप्रसङ्गोऽपि नास्ति। अतः क्रमित्वा इति रूपं भवति। अतः रूपत्रयं भवति, क्रान्त्वा क्रन्त्वा क्रमित्वा इति रूपत्रयमत्र अवगन्तव्यं क्रमधातोः विषये। पूर्णश्च इति वेट् पूर्वं पठितं सूत्रं स्मारयति। अतः पवित्वा पूत्वा, इटः पक्षे तर्हि तस्य कित्वं भवति, तस्मात् इटः पक्षे नक्त्वा कित्वा भावः भवति नक्त्वा सेट्, तस्मात् तत्र सार्वधातुकार्धधातुकयोः गुणः भवति, अवादेशः भवति, पवित्वा इति सिद्ध्यति। इडभावपक्षे पूर्णश्च इत्यनेन यस्मिन् पक्षे इट् न भवति तस्मिन् पक्षे तत्र पूत्वा इत्येव भवति, नाम कित्वं भवत्येव क्त्वः इति कृत्वा सार्वधातुकार्धधातुकयोः इत्यनेन इगन्तलक्षणः गुणः अपि न भवति, पूत्वा इति च तत्र रूपं भवति इति भावः। समीचीनम्। इदानीम् अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति। जान्तनशां मूले पश्यामश्चेत् जान्तनशां विभाषा इत्यस्ति सूत्रम्। तत्र जान्तानां नशेश्च लोपः वा स्यात् त्वि परे। कथमयमर्थः लब्धः इति चेत् तत्रैव षाष्ठमिदं सूत्रं भवति, यद्यपि क्रमश्च क्त्वि इत्यतः अग्रे भवति तस्मिन्नेव चतुर्थे पादे। आदौ पदच्छेदं पश्यामः। जान्तनशाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति, विभाषा इति प्रथमान्तं भवति। तत्र जान्ताश्च नश च, जान्तनशा नशः तेषां जान्तनशाम् इति इतरेतरयोगद्वन्द्वः अवगन्तव्यः। जः अन्ते येषान्ते जान्ताः, जः अर्थात् जकारः इत्यस्ति। तत्र श्नान्नलोपः इत्यतः नलोपः इत्यनुवर्तते, त्वि स्कन्दिसेन्दोः इत्यतः क्त्वि इति च अनुवर्तते। सम्यक्। अतः तत्र सूत्रार्थः व्याख्याता कथयन्नेव अस्ति। श्नान्नलोपः इत्यतः नलोपः इति त्वि स्कन्दिसेन्दोः इत्यतः क्त्वि इति च अनुवर्तते। तदाह जान्तानाम् इत्यादि सूत्रार्थः द्रष्टव्यः। जान्तानां नशेश्च नलोपः वा स्यात् क्त्वि परे इत्युच्यते। अतः भञ्जो आमर्दने इति धातुः ओदित् नान्तत्वं जकारान्तत्वं च तस्य भवति। अतः परतः यः नाम परतः क्त्वाप्रत्ययः भवति समानकर्तृकयोः पूर्वकाले इति। अतः नलोपः विकल्पेन, अतः भक्त्वा भङ्क्त्वा इति रूपद्वयमपि भवति। तदेव कथयति व्याख्याता। भक्त्वा भङ्क्त्वेति भञ्जो आमर्दने इत्यस्य रूपं। ततः रक्त्वा रङ्क्त्वा कथयति रञ्जरागे इत्यस्य रूपं। सम्यक्। कथयति नष्ट्वा नष्ट्वेत्यत्राह, तथा नष्ट्वा। तत्र व्याख्यायां प्रथमे प्रयोगे प्रथमे रूपे अनुस्वारः स्थापनीयः। नष्ट्वा नष्ट्वा इत्यत्र आह मस्जि इति मूले पश्यन्तु। मस्जि नशोर्झलि एवं खलु इत्यनेन सूत्रेण नुमागमः भवति। तदर्थं झलपरकत्वम् अपेक्षितं भवति इत्युच्यते। अतः नुं तु भवत्येव, पक्षद्वयेपि भवति, परन्तु एतेन तस्य विकल्पेन लोपः भवति। अतः नुमः नाम
नुं रूपस्य नकारस्य लोपपक्षे नष्ट्वा न श त्वा एवं खलु। ततश्च नष्ट्वा इति लोपाभावपक्षे, लोपपक्षे तु नष्ट्वा इति व्याख्याता कथयति तस्य पक्षे लोपः। आमां नशो नकारस्य ज्ञान्तनशामित्यनेन पाक्षिकः लोपः इत्यर्थः। सम्यक्, अस्तु। तर्हि एतद् रूपद्वयं भवति। अग्रे कथयति हृदादिभ्यश्च इति इटपक्षे नशित्वा, एवं खलु। नाम इडागमः भवति इति कृत्वा मस्सिनशोर्झलि इति झलपरकत्वं न लभ्यते इति कृत्वा नुं न भवति। नुं न भवति चेत् तर्हि नुमः प्रसङ्गः, तस्य लोपप्रसङ्गोऽपि न भवति। अतः नशित्वा इति रूपं भवति। अतः नष्ट्वा, नष्ट्वा, नशित्वा एवमत्र रूपेषु भेदः द्रष्टव्यः। सम्यक्। अग्रे अत्र वार्तिकमस्ति, तत्र व्याख्याता कथयति झलादाविधि। मूले पश्यामश्चेत् झलादाविधिवाच्यम् इति दृश्यते वार्तिकम्। कथयति जान्तनशां विभाषा इति नलोपविकल्पः झलादौ इत्यर्थः। नाम झलादिः क्तः परतः यदा भवति, क्त्वा परतः झलादिः यदा भवति तदैव अयं नलोपः विकल्पेन कर्तव्यः इति भावः। किं फलं? कथयति नेह अंजित्वा उदित्वात् वेट्। कथयति इति झलादित्वा भावात् जान्तरशामिति न लोपो नेति भावः पक्षे अक्त्वा अङ्क्त्वा, एवं खलु। कथयति इडभावपक्षे झलादित्वात् न लोपविकल्पः इति भावः, एवं खलु। किमुच्यते? इटि झलादित्वाभावात्। आम्, अस्तु, तत्तु उक्तं। पक्षे इति किमुक्तम्? इडभावपक्षे, नाम यस्मिन् पक्षे इडभावः न, इटः अभावः भवति, झलादित्वात् न लोपविकल्पः। अतः रूपद्वयम् अक्त्वा अङ्क्त्वा। अञ्ज इति जकारस्य तु कुत्वम् अपि द्रष्टव्यम्, एवं खलु। नकारस्य परसवर्णत्वं, तस्य अनुस्वारत्वं, ततः अनुस्वारस्य परसवर्ण इत्यनेन परसवर्णत्वं भवति अङ्क्त्वा इति सिद्ध्यति। अङ्क्त्वा एतदनन्तरं मूले पूर्णविरामः स्थापनीयः। ततः अग्रिमः विचारः अस्ति तत्र। जनसन खनान् सञ्झलोः इति आत्वं। सम्यक्। खनु अवधारणे व्याख्याता कथयति आत्वमिति खनु अवधारणे उदित्वात् वेट्। अतः तत्र इट्वा इडभावपक्षे खात्वा इति भवति। खा नाम खा खन् क्त्वा, खन् त्वा। सम्यक्। तर्हि खन्त्वा इत्यवस्थायां तत्र आत्वं भवति। खनु अवधारणे उदित्वात् वेट् कथयति, तदेव कथयति। इडभावपक्षे झलादित्वात् जनसनखनां सञ्चलोः इति आत्वमित्यर्थः। अतः खात्वा इति भवति। सम्यक्। दित्वेति तत्र कथयति मूले द्यतिस्यति मास्थामित्येति ईत्वं कथयति दो अवखण्डने इत्यस्य रूपं। तर्हि दो आदेशोपदेशेन आत्वं भवति। क्त्वा प्रत्ययः दा त्वा। द्यतिस्यति मास्थामित्येति इत्यनेन सूत्रेण इत्वं भवति दित्वा इति भवति। सित्वेति कथयति शो अन्तःकर्मणि इत्यस्य रूपं स्यति। द्यतिस्यति, स्यति इत्यनेन अयं धातुः गृह्यते, शोपदेशः। अतः एतेन नाम आदेशोपदेशः इत्यनेन आत्वं भवति, ततः इत्वं भवति सित्वा इति रूपम् आयाति। ततः मित्वा मा धातोः रूपं द्यतिस्यति मास्था, द्यतिस्यति मास्थामित्येति मा इत्येतस्य रूपं भवति। मा त्वा इत्वं मित्वा। स्था धातोः स्थित्वेति कथयति स्था धातोः रूपं स्पष्टम् अस्ति। स्था त्वा स्थित्वा इत्वं भवति। द्यतिस्यति मास्था, द्यतिस्यति मास्था मा, द्यतिस्यति मास्था। कथं सूत्रं? सम्यगेव उच्यमानमस्ति मया। द्यतिस्यति मास्थामित्येति। अस्तु, अग्रे कथयति धा धातोः क्त्वा प्रत्यये आह दधातेर्हिः। एवं खलु। नाम क्त्वा प्रत्यये परतः हि इति आदेशः
भवति। एतदपि सूत्रं पूर्वं प्रवृत्तम्। अतः हित्वा कथयति ओहाक्त्यागे इत्यस्य क्त्वायां हि भावं दर्शयति जहातेश्च क्त्वी। सूत्रमग्रिमं पठनीयं वर्तते। सम्यक्। तस्यापि हित्वा भवति, परन्तु तत्र हि भावार्थं सूत्रं भिन्नं वर्तते। तच्च सूत्रम् अग्रे पठनीयमस्ति, मूले व्याख्यायां च दृश्यते। जहातेश्च क्त्वी इति वर्तते। जहातेः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं, क्त्वी इति प्रथमान्तं भवति। तत्र प्रकृते हित्वेति, नाम हि इति ददहातेर्हिः इत्यतः एव ग्राह्यः खलु, तस्मादेव हिः इति अनुवर्तते। अतः जहाते नाम ओहाक्त्यागे इति यः धातुः वर्तते तस्य स्थाने हि इति आदेशः भवति। यदा क्त्वा प्रत्ययः परतः भवति तदा हि त्वा हित्वा त्यक्त्वा इत्यर्थः इति कथयति। हाङस्त्विति मूले पश्यन्तु, हाङस्तु हात्वा कथयति। जहातेश्च क्त्वी इति हि भावविधौ जहातेश्च इति निर्देशात् ओहाक्त्यागे इत्यस्य ग्रहणं, न तु ओहां गतौ इत्यस्य तस्य भ्रियाम् इति इत्वे जिहातेरिति निर्देशः पत्तेः एवमस्ति। अतः तत्र तु हात्वा इत्येव भवति इति भावः, हि भावः न भवति इति उच्यते। जग्ध इति मूले पश्यन्तु, अदो जग्धिर्ल्यप्ति इति जग्ध्वा कथयति। जग्धक्त्वा इति स्थिते झषस्ततोर्धोधः इति धः झरोझरि स्वर्णे इति प्रकृतिधकारस्य पाक्षिको लोपः। सम्यक्। वस्तुतः मूलतः अत्र धातुः कः इति चेत् अदभक्षणे इति धातुः भवति। अतः जग्ध्वा इति सिद्ध्यति। सम्यक्। इति अयं कश्चन विशेषः पठितः। बहवः विषयाः नाम इट् सम्बद्धः चर्चा अपि च तत्र अग्रे सूत्रं व्याख्याता इङ्गितं करोति। समासे मूले पश्यामश्चेत् समासे नञ् पूर्वे क्तो ल्यप् इति। समासे इति सप्तम्यन्तं भवति। ततश्च अनै पूर्वे इत्यपि सप्तम्यन्तं भवति। समासे इति पदस्य विशेषणमिदं भवति। क्त्वः इति षष्ठ्यन्तं भवति। ल्यप् इति प्रथमान्तं भवति। तत्र न नै अनै, अनै पूर्वं यस्मिन् सः अनै पूर्वः, तस्मिन् अनै पूर्वे। कः सः अनै पूर्वः चेत् समासः, कश्चन समासः इति भावः। तस्मिन् समासे क्त्वा प्रत्ययः यः भवति तस्य स्थाने ल्यप् इति आदेशः भवति इत्युच्यते। परन्तु पूर्वपदं तत्र नै न स्यात् इति व्याख्याता कथयति। अनै पूर्व इति द्वारद्वयं जातं व्याख्यायाम्, एकम् अपसारणीयम्। अस्तु। अनै पूर्वे इति पर्युदासात् अव्ययपूर्वपद इति लभ्यते इति मत्वा आह अव्ययेत्यादितुगिति एवं खलु। तत्र पर्युदाससदृग्राही इति खलु। अतः नै किमस्ति, अव्ययमस्ति। अतः तद्भिन्नः तत्सदृशः एव तत्र अपेक्षितः, नाम अव्ययमेव अपेक्षितमिति भावः। एवं खलु। कथयति अव्ययपूर्वपदे अनै समासे क्त्वः ल्यवा वा इति जातं, तत्र बकारः कर्तव्यः, ल्यबादेशः इति। ल्यबादेशः स्यात् एवं खलु इति सूत्रस्य अर्थः भवति। सम्यक्। अत्र उदाहरणानि वर्तन्ते। किञ्च तत्र दलकृत्यमपि अस्ति, तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उत्तरकृतन्तप्रकरणस्यास्य अस्माकं क्रमे अयं नवदशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।